श्री दक्षिणामूर्ति स्तोत्रम् विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतम् यथानिद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम श्री श्रीदक्षिणा बीजस्यान्तरिवाङ्कुरो जगदिदम्, प्राक् निर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजृम्भयत् महा, योगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकम् असत् कल्पार्धकम् भासते साक्षात्त्वमसीदिवेदवचसा यो बोधयत्याश्रितान् यः साक्षात्कर्णाद्भवीन्न पुनरावृत्ति भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमः दीपप्रभास्वरम् ज्ञानं यस्य तु च ुरादिकर्णद्वारा बहिस्पन्दते जानामीति भान्तमनुभाति ये तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये न श्रीदक्षिणा मूर्तये देहं प्राणमपीन्द्रियाण्यपि चलाम् बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपमास्त्वहमिति भ्रान्त्या वादिनः मायाशक्तिविलासकल्पितमः व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशः मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत् पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये न मदम् श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्ववस्थास्वपि व्यावृत्तास्वनुवर्तमा नमः मित्यन्तस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजताम् यो भद्रया मुद्रया तस्मै श्रीगुरुमूर्तये नम इदम् श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामिसम्बन्धितः शिष्याचार्यतया तथैव पितृपुत्राः अध्यात्मना भेदतः स्वप्ने जागृतिवाय एष पुरुषः माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये न इदम् श्रीदक्षिणामूर्तये फलश्रुति भूरम्भास्यनलो निलोम्बरमहर्नाथो हिमांशुः पुमान् इत्याभातिचराचरात्मकमिदम् यस् मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते यस्मात् यस्मात्परस्माद्विभोः तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये